त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे
प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा
हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय
दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव।
त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे
प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे
प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा
राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्वत्समारम्भात्
मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। राघवस्वत्समारम्भात् मयि यत्नपरो भवेत्।